ओम श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वाविंशं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरपुरा चरन् विभो धर्मपतान् गृहाश्रमी गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलाम्। स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः ददौ भवन्नामयुते सुते रतिम्। समृत्युकाले यमराजकिङ्करान् भयङ्करास्त्रीन् अभिलक्षयन् भिया पुरामनाक् त्वत्स्मृतिवासनाबलात् जुहाव नारायणनामकं सुतं। दुराशयस्यापि तदा त्वनिर्गत त्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतु भवदीयपार्षदाः चतुर्भुजा पीतपटा मनोहराः। अमुं च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुदु बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन्। भवन्तु पापानि कथं नु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिदा भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे। श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भो जन्मसहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरे इति प्रभो त्वत्पुरुषा बभाषिरे। नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्यगौगान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इतीरितैर्याम्यभटै उपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम्। अत श्रीमन्नारायणीये द्वाविंशं दशकं समाप्तं। श्रीहरये नमः। रमारमण गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।